निर्भेदाभ्यां विशेषाद्विवचनविषयाभ्यां भाभ्यामूढ्यां तुभ्यं च क्षेमदेभ्यः सरस्य विलसल्लोचनेभ्यो नमोऽस्तु। गच्छन् सौगन्धिकार्तं पत्सहनमतः पुच्छमच्छस्य भीमः क्रोद्धर्तुं नाशकत्सत्त्वममरोपशा भीषयामास चेति पूर्णज्ञानोदसोऽस्ते घृतमोपशो श्रीमदानन्दतीर्थक्रीडामात्रं तदेतत्प्रमददसुधियां मोहकद्वेषभाजां बह्वीकोटिरटीककुटिलकटमतीनुत्कटाटोपकोपान्द्राक्षत्वं सत्तरत्वाच्चरणदगदया पोथयामासितारेन् उन्मथ्या तथ्यमिथ्यातोचनोचनादुत्पतस्तां तथान्यान् प्रायच्छस्वप्रियायै प्रेतमकुसुमं प्राणतस्मै नमस्ते। देहादुत्क्रामितानामधिपतिरसतामक्रमादुक्रबुद्धिक्रुद्धक्रोधैकवश्यक्रिमयोनिमां दुष्कृते निष्क्रियार्थं चक्रे भूचक्रमेत्यक्रकचमिव सतां चेत्सकष्टशास्त्रं दुस्तर्कं चक्रपाणेर्गुणगणविरहं जीवतां चाधिकृत्य तद्दुष्प्रेक्षानुसारात् कतिपयपुनरैरादृतो निर्विसृष्टो ब्रह्माहं निर्गुणोऽहं विततमिदमिति केशपाषण्डवादः तद्युक्त्या भासजालप्रसरविशतरोद्दाहदक्षप्रमाणज्वालामालाधराग्निः पवनविजेते देवतारस्तृतीयः आक्रोशं तो निराशा भयभरविवसस्वाशया छिन्नदर्पावाशं तो देशनाशस्तुतिपदकुधियां नाशमाशादशाशो धावन्तो